नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायमार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। यमाग्रजं। छायमार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनं समाभासं रविपुत्रं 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 यमाग्रजं। छायमार्ताण्डसम्भूतं तं नमामि। शनैश्चरम्। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायमार्ताण्डसम्भूतं तं नमामि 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 शनैश्चरम्। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। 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 रविपुत्रं यमाग्रजं। छायमार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनं समाभासं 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 रविपुत्रं यमाग्रजं। छायमार्ताण्डसम्भूतं तं नमामि शनैश्चरम्।